देवसवितः प्रसुवा सत्यं त्वर्तेन परिषिञ्चामि अमृतं भवतु अमृतोपस्तरणमसि ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा भूमिदेव्यै नमः ॐ काश्मीरफलद्वयं महानैवेद्यं निवेदयामि कर्पूरताम्बूलं समर्पयामि अमृतापिधानमसि ॐ भूमिर्धेनुर्धरणि लोकधारिणी उद्धृता शिवराहेण कृष्णेन शतबाहुना मृत्तिकेहन मे वृष्णे यन्मया दुष्कृतं कृतं भूमिदेव्यै नमः समस्त अपराध क्षमापणार्थं सर्वमंगलावाप्त्यर्थं आनंदकर्पूर नीराजनं संदर्शयामि जय बोलो लक्ष्मी नृसिंह भगवान की जय ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चंद्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति भूमिदेव्यै नमो नमः वेदोक्त मंत्र पुष्पांजलिं समर्पयामि आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः मनसाभीष्ट प्रार्थनाः समर्पयामि अथ अस्माकं मुख्यमन्त्रिणः रक्षाबन्धनं करिष्ये ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथ वनमाली गदीशार्ङ्गी शंखे चक्रे च नन्दके श्रीं नारायणो विष्णुः वासुदेवोऽभिरक्षतु अथ भूसूक्तेन प्रार्थना ओम भूमिर्भौम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थिते देव्यदितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गाः पृष्टिरक्रमेदसनन् मातरं पुनः पितरं च प्रयन्सुवः त्रिगं श्रद्धामविराजति पतङ्गाय शिश्रिये प्रत्यस्य महद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्याख्यन्महिषः सुवः यत्वा क्रुद्धः परोपमन्युना यदवत्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समाभरन् मनोज्योतिर्जुषतामाज्यं विच्छिन्नै यज्ञगोसमिमं दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवा इहादयन्ता सप्तते अग्ने समिधः सप्त जिह्वा सप्त ऋषय सप्तधाम प्रियाणि सप्तहोत्रा यजन्ति सप्तयोनिरावृत्वानेना ध्रुवं देवो बृहस्पतिः ध्रुवं त इन्द्रश्चाग्निश्च राष्ट्रं धारयता ध्रुवम् स्थापन मुहूर्तः शुभ मुहूर्तोऽस्त्वेत्यनुगृह्णन्तु सुमुहूर्तोऽस्तु वेद समृद्धिरस्तु शास्त्र समृद्धिरस्तु आगम समृद्धिरस्तु नित्य सेवा प्रयुक्त सकलागमाभिवृद्धिरस्तु అత్యంత పవిత్రమైన అత్యంత పుణ్యభరితమైన సందర్భం ఇది.
గౌరవనీయ ముఖ్యమంత్రి తెలంగాణ రాష్ట్ర ప్రజల ఓం నిత్య జీవన సౌభాగ్యం కోసం చేస్తున్న పూజా కార్యక్రమం ఇది. మంగళాయ బుధాయ చ